ओम श्री गणेशाय नमः। अथ श्री आदित्य हृदय स्तोत्रम् विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त्य ऋषिः अनुष्टुप् छन्दः। श्री आदित्य हृदय भूतो भगवान ब्रह्मा देवता। ओम बीजम् रश्मिमतेरिति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकम् निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान्नरीन् वत्स समरे विजयस्यसि। आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वहनिः प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्येता दिवाकरः हरिदस्वः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्ख शिशिरनाशनः व्योमनाथस्तमो वेदीर्यजुहुसामपारगः घनवृष्टिरपां मित्रो विन्द्यवीथि प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्त सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाग्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोक्यसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष प्रभुः सर्वरोगनाशक श्री सूर्यस्तवराजस्तोत्रम् विनियोगः। ओम श्री सूर्यस्तवराजस्तोत्रस्य श्री वसिष्ठऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षय पूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ओम रतस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं
पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषा स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। अथ श्री आदित्यकवचं विनियोगः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदिच्छन्दसि घृणिरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहेश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च
ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधान शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान्नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्ये स तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वहनिः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्येता दिवाकरः हरिदस्वः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेदीर्यजुहुसामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाग्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोक्यसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष प्रभुः सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्र विनियोगः ओम श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे
पाठे विनियोगः। ॐ रतस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषां स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत् सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। अथ श्री आदित्यकवचं विनियोगः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदिच्छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगतपते अयातयामं तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि
कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधान शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान्नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्ये स तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्येता दिवाकरः हरिदस्वः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेदीर्यजुहुसामपारगः घनवृष्टिरपां मित्रो विन्द्यवीथि प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाग्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोविनिघ्नाय रुचये लोक्यसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष प्रभुः सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम् विनियोगः ओम श्री सूर्यस्तवराजस्तोत्रस्य श्री वसिष्ठ ऋषिः
अनुष्टुप् छन्दः श्रीसूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ॐ रतस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषां स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत् सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। अथ श्री आदित्यकवचं विनियोगः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप्-जगदीच्छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः
साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानशुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान्नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्येता दिवाकरः हरिदस्वः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेदीर्यजुहुसामपारगः घनवृष्टिरपां मित्रो विन्द्यवीथि प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाग्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोक्यसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष प्रभुः सर्वरोगनाशक
श्रीसूर्यस्तवराजस्तोत्र विनियोगः। ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः। श्रीसूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ॐ रतस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवस्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतिः इत्येषा स्तव इष्टः सदा मम श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। अथ श्री आदित्यकवचं विनियोगः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदिच्छन्दसि घृणिरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्व्रतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रधनः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगतपते
अयातयामं तं कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्व्रतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानशुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्।